विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम्। आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुं श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोका प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरं करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथश्च सुदर्शनञ्च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम्। आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुं श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोका प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरम् करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथश्च सुदर्शनञ्च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम् आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुं श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोका प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरं करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथश्च सुदर्शनञ्च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम्। आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुम्। श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोकाः प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरम्। करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने। श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथश्च सुदर्शनञ्च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम्। आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुम्। श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोकाः प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः। जीवस्थूलादित्रयं शरीरम् करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथश्च सुदर्शनञ्च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम्। आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुं श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोका प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरं करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथश्च सुदर्शनञ्च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकम् भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम् आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुं श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोका प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरं करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथश्च सुदर्शनं च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम् आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुं श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोका प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरं करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथश्च सुदर्शनं च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम्। आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुं श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोका प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरं करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति। श्रीविश्वनाथश्च सुदर्शनञ्च। विश्वेश्वराय भवरोगविनाशकाय गङ्गातरङ्गधवलीकुलवासकायं ज्योतिर्मयाय शिवलिङ्गप्रकाशकाय काशीश्वराय सततं प्रणमामि तुभ्यम्। विश्वं प्रकाश सततं सकलं प्रदाय मोक्षैकधाम कृतदान सदा जनाय आनन्दसिन्धुविलयाय सुविग्रहाय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। वाराणसीपुरनिरन्तरसेविताय गङ्गाधराय शशिखण्डसुशोभिताय व्यालाधिराजनिजमौलिसुवेष्टिताय विश्वेश्वराय सततं प्रणमामि तुभ्यम्। श्रीकाशिकायां स्थितदिव्यलिङ्गं प्रकाशते लोकहिताय नित्यम्। श्रीविश्वनाथस्तव नाम व्यापकं भूतादिवासं प्रणमामि नित्यम्। नद्यादिमृगयादिगणैकसुसेवितं देवादिमन्वादिजनेषु पूजितम्। आनन्दकन्दं परमं सुमङ्गलं श्रीविश्वनाथं प्रणमामि नित्यम्। कैवल्यनिर्माणसुशान्तिधामदम् ऐश्वर्यमानन्दसुधाप्रदं प्रभुं श्रीशङ्करं सर्वजनेषु वन्दितं श्रीविश्वनाथं प्रणमामि नित्यम्। नानाविलासैः परिपूरितोऽपि सदा उदासीन सदा विरागी त्वयैव दत्तं सकलं सुसम्पदं भुञ्जन्ति लोका प्रणमामि तुभ्यम्। महाशमशाने निवसत् सदाशिवः जीवस्थूलादित्रयं शरीरम् करोति भस्मं सप्रदत्तज्ञानात् नमामि शम्भो तव पादयुग्मम्। इत्याष्टकं शङ्करनामशोभितं ये पठन्तीह सदा दिने दिने श्रीशम्भुभक्ति हृदये भविष्यति श्रीविश्वनाथस्य सुदर्शनं च।